श्रीशनैश्चरे स्तोत्रम् ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करी पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहकासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरस्य ईशानः सुरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमे पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौरिर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः स निर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयात् विमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगात् विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करी पातु
बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभासनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहकासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरश्च ईशानः सूरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमे पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः स निर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयात् विमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगात् विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु
सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः सम्वर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहकासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरस्य ईशानः सुरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमे पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरिर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः स निर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठे पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयात् विमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगात् विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राकेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करी पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं
सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः सम्वर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहगासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरस्य ईशानः सुरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमी पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरैर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः सनिर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत् बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करी पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः
शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः सम्वर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहगासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरस्य ईशानः सुरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमे पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः स निर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयात् विमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगात् विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नामबलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो
दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहकासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरश्च ईशानः सूरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमे पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः स निर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करी पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नामबलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहकासुतः
केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरस्य ईशानः सूरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गरेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमी पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः सनिर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत् बद्धो मुच्येत बन्धनात् रोगी रोगात् विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेवरः कामं शनिश्चान्त्रदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरः क्षेमं चकारे स्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छायासुतुवतु कोटराक्षो दृशो पातु शिखीकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवर्तकः पातु भुजौ मे भयदुवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नामबलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रास्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविशशिः कुजो बुधो गुरुः काव्यो भानुजो सिंहकासुतः केतुर्देवपतिर्बाहु कृतान्तो निरतिस्तथा शशि मरुत्कुबेरस्य ईशानः सूरात्मभुः विष्णुर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता
राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गणेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभु महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिर्वृक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमे पुष्पप्रिया श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेर्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यु भक्तिमान्यास्तवं सदा विशेषतः स निर्दिने पीडा तस्य विनश्यति जन्मलग्ने स्थिर्वापि गोचरे क्रूरराशिकी दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयिद्यः शनिं भक्त्या समे पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखविमुच्यते बाधायान्याग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयात् विमुच्येत् बद्धो मुच्येत् बन्धनात् रोगी रोगात् विमुच्येत् नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा रागेव कामं शनिश्चान्त्रदधे तदा।